पूज्यं सर्वरक्षाकरं विभुं पार्वती हृदयानंदं शास्तारं प्रणमाम्यहम्। विप्रपूज्यं विश्ववंद्यं विष्णुशंभो प्रियं सुतं क्षिप्रप्रसादनिरतं शास्तारं प्रणमाम्यहम्। मत्तमातंगगमनं कारुण्यामृतपूरितं सर्वविघ्नहरं देवं शास्तारं प्रणमाम्यहम्। अस्मत्कुलेश्वरं देवं अस्मशत्रुविनाशनं अस्मदिष्टप्रदातारं शास्तारं प्रणमाम्यहम्। पाण्ड्येश वंशतिलकं केरले केलिविग्रहं आर्तत्राणपरं देवं शास्तारं प्रणमाम्यहम्। पञ्चरत्नाख्यमेतद्यो नित्यं शुद्धपटे नरः तस्य प्रसन्नो भगवान् शास्ता वसति मानसे। इति श्री धर्मशास्तुः पञ्चरत्नं समाप्तम्।